नवरात्रिविशेष स्तोत्र श्री श्रीगणेशाय नमः नमस्ते स्तुते महादेवी शिवे शिवेकल्याणशाम्भवी प्रसीदवेदविनुते जगदम्बनमस्तु ते जगतामादिभूता त्वं जग त्वं जगदाश्रया एकाप्यनेकरूपासि जगदम्ब नमस्तु ते सृष्टिस्थिते विनाशाणां हेतुभूते देव विनुते जगदम्ब नमस्तु ते सर्वेश्वरि नमस्तु गम्यं सर्वसौभाग्यदायिनी सर्वशक्तियुतेन ते जगदंब नमस्तु ते विविधारिष्टशमनि त्रिविधोत्पातनाशिनि देवी ललिते जगदम्ब नमस्तु ते प्रसीदकरुणासिन्धो परा यतो नास्ति महादेवी जगदम्ब नमोस्तु ते शत्रुञ्जयि जयं देहि सर्वन्कामाश्च देहि मे भयन्नाशययोगश्च जगदम्ब नमोस्तु ते जगदम्ब नमस्तु ते हि ते जे जयशम्भोदयिते महामते कुलदेवी नमस्तुते सदा हृदि मे तिष्ठयतोऽसि सर्वदा तुळगापुरनिवास्यान्या देव्या य पठेत् प्रयतो भक्त्या सर्वान् कामान् स आप्नुयात्